ओमित्येतद्यस्य बुधैर्नाम गृहीतं यद्भासेदं भाति समस्तं वियदादि यस्याज्ञातः स्वस्वपदस्था विधिमुख्यास्तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। नम्राङ्गाणां भक्तिमतां यः पुरुषार्थं त्वात् क्षिप्रं हिन्त च तत्सर्वविपत्तिः पादाम्बोजदस्तनितापस्मृतिमीशं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। मोहध्वस्त्वैवैनिकवैयासिकमुख्याः संविन्मुद्रा पुस्त्रकवीणाक्षा गुणान्यम् हस्ताम्भोजैर्भव्रतमाराधितवन्तस्तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। भद्रारूढं भद्रदमाराधयितॄणां भक्तिश्रद्धापूर्वकमीशं प्रणमन्ति आदित्यायां वाञ्छितसिद्ध्यै करुणाब्धिं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। गर्भान्तहस्ता प्राणिनयेत भवपाशश्चेदे दक्षं निश्चितवन्तः शरणं यम् आराध्याङ्घ्रिप्रस्फुरदम्भोरुहयुग्मं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। वक्त्रं धन्याः संस्कृतिवाध्ये रतिमात्राद्भीताः सतः पूर्णशशङ्काद्युतियस्य सेवन्ते ध्यासीनमनन्तं वटमूलं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। तेजः सोमैरङ्गदसङ्घट्टितभास्वान्माणिक्योद्धैर्भासितविश्वो रुचिरैर्यः तेजोमूर्तिं खानिलतेजः प्रमुखाब्धिं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। दद्याद्यादिद्रव्यकर्माण्यखिलानि त्वक्त्वा काङ्क्षां कर्मफलेष्वत करोति यज्ञिज्ञासां रूपफलार्थी क्षितिदेवस्तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। क्षिप्रं लोकेयं भजमानः पृदुपुण्यः प्रध्वस्तादि प्रोङ्गितसंस्कृत्यखिलार्तिः प्रत्यग्भूतं ब्रह्मपरं संरमन्ते यस्तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। नानेत्येवं यन्मुनुमध्यस्थितवर्णान् भक्ताः काले वर्णगृहीत्यै प्रजपन्तः मोदन्ते सम्प्राप्तसमस्तश्रुतितन्त्रास्तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। मूर्तिश्चायनिर्जितं मन्दाकिनी कुन्द्रपाले याम्भोराशिसुधाभूतिसुरेभायस्या भाभ्रा हासविदौ दक्षशिरोधिस्थं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि।
तप्तस्वर्णछायजटाद्यूट कटाः प्रोद्बद्वीची वल्ली विराजत्सुरसिन्धुम् नित्यं सूक्ष्मं नित्यनिरस्ताखिलदोषम् तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि येन ज्ञातेनैव समस्तं विदितं स्याद्यस्मादन्यद्वस्तु जगत्यां शशशृङ्गम् यं प्राप्तानां नास्ति परं प्राप्यमनादिं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि मत्तो मारो यस्य ललाटाक्षि भवाग्निस्फूर्गतील प्रोषितभस्मीकृतदेहः तद्भस्मासीद्यस्य सुजातः पटवासस्तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि ह्याम्भोराशौ संस्कृतिरूपे लुठतां तत्परां गन्तुं यत्पदभक्तिर्दृढनौका सर्वाराज्यं सर्वगमानन्दपयोनिधिं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि मेधावीशादिन्दुवतंसं धृतवीणौ कर्पूराभां पुस्तकहस्तं कमलाक्षं चित्ते ध्यायन्यस्य वपुर्ध्रां निमिषार्धं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि धाम्नां धाम प्रौढरुचीनां परमं यात्सूर्यादीनां यशस्य हेतुर्जगदादेः एतावान्यो यस्य न सर्वेश्वरमीड्यं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि प्रत्याहार प्राणनिरोधादि समर्थैर्भक्त्यैर्धान्तैः संयुतचित्तैर्यतमानैः स्वात्मत्वेन ज्ञायत एव त्वरयायस्तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि न्यांसीभूतान् प्राणिनयेत्पनलदाता चित्तान्तस्थः प्रेरयति स्वे सकलेऽपि कृत्ये देवः प्राक्तनकर्मानुसरः संस्थं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि प्रज्ञामात्रं प्रापितसंभिन्नजभक्तं प्राणेच्छादे प्रेरयितारां प्रणवार्थं प्राहुप्राज्ञाविदितानुश्रवतत्त्वास्तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि यस्यां ज्ञानदेव नृणां संस्कृतिबोधो यस्य ज्ञानदेव विमोक्षो भवतीति स्पष्टं ब्रूते वेदसिदो देशिकमाद्यौ तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि चन्ने विद्यारूपपटेनैव च विश्वं यत्राद्यस्तं जीवपदे सत्त्वमपीदं भानोर्भानुष्वम्भुवदास्ताखिलवेदं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि स्वापस्वप्नजाग्रदवस्थापि न यत्र प्राणस्वेत सर्वगतो यः सकलात्मा
కూటస్థో యఃకేవల సచ్చిత్సుఖరూపస్థం ప్రత్యంచం దక్షిణవక్త్రం కలయామి. ఆహేత్యవం విస్మయమీయుర్ముఖ్యా జ్ఞాతే యస్మిన్ స్వాత్మతయానాత్మవిమోహః ప్రత్యగ్భూతే బ్రహ్మణి యాతః కథమిద్ధం తం ప్రత్యంచం దక్షిణవక్త్రం కలయామి. ఆహేత్యవం విశ్వయమీయుర్మునిముఖ్యా జ్ఞాతే యస్మిన్ స్వాత్మతయానాత్మవిమోహః ప్రత్యగ్భూతే బ్రహ్మణి యాతః కథమిద్ధం తం ప్రత్యంచం దక్షిణవక్త్రం కలయామి. యైషారమ్యైర్మతమయూరాభిధివృత్తైరాధౌ క్లుప్తాయన్మునివన్యైర్మునిభంగీ తామేవైతాం దక్షిణవక్త్రః కృపయా సావూరి కుర్యాద్దేశిక సామ్రాట్ పరమాత్మా. యైషారమ్యైర్మతమయూరాభిధివృత్తైరాదౌ క్లుప్తా యన్మనువన్యైర్మునిభంగీ తామేవైతాం దక్షిణవక్త్రః కృపయా సావూరి కుర్యాద్దేశిక సామ్రాట్ పరమాత్మా పరమాత్మా. ఇతి శ్రీ దక్షిణామూర్తి వర్ణమాలా స్తోత్రం సంపూర్ణం. ఓమిత్యేతద్యస్య బుధైర్నామ గృహీతం యద్భాసేదం భాతి సమస్తం వియదాది యస్యాజ్ఞాతః స్వస్వపదస్థా విధిముఖ్యాస్తం ప్రత్యంచం దక్షిణవక్త్రం కలయామి. నమ్రాంగాణాం భక్తిమతాం యః పురుషార్థం త్వా క్షిప్రం హింత చ తత్సర్వవిపత్తీః పాదాంబోజదస్తనితాపస్మృతిమీశం తం ప్రత్యంచం దక్షిణవక్త్రం కలయామి. మోహద్వస్త్వై వైణికవైయాసికముఖ్యాః సంవిన్ముద్రా పుస్త్రకవీణాక్షా గుణాన్యం హస్తాంబోజైర్భవ్రతమారాధితవంతస్తం ప్రత్యంచం దక్షిణవక్త్రం కలయామి. భద్రారూఢం భద్రదమారాధయితృణాం భక్తిశ్రద్ధాపూర్వకమీశం ప్రణమంతి ఆదిత్యాయాం వాంఛితసిద్ధ్యై కరుణాబ్ధిం తం ప్రత్యంచం దక్షిణవక్త్రం కలయామి. గర్భాంతహస్తా ప్రాణినయేత భవపాశశ్చేదే దక్షం నిశ్చితవంతః శరణం యం ఆరాధ్యాంగ్రి ప్రస్ఫురదంభోరుహయుగ్మం తం ప్రత్యంచం దక్షిణవక్త్రం కలయామి. వక్త్రం ధన్యాః సంస్కృతివాध्ये రతిమాత్రాద్భీతాః సతః పూర్ణశశంకాద్యుతియస్య సేవంత్యే ధ్యాసీనమనంతం వటమూలం తం ప్రత్యంచం దక్షిణవక్త్రం కలయామి.
तेजः सोमैरङ्गदसङ्घट्टितभास्वान्माणिक्योद्धैर्भासित विश्वो रुचिरैर्यः तेजोमूर्तिं खानिलतेजः प्रमुखाब्धिं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि दद्याद्यादिद्रव्यकर्माण्यखिलानि त्वक्त्वा काङ्क्षां कर्मफलेष्वत करोति यज्ञिज्ञासां रूपफलाद्धीक्षितिदेवस्तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि क्षिप्रं लोकेयं भजमानः पृदुपुण्यः प्रध्वस्तादि प्रोङ्गितसंस्कृत्यखिलार्तिः प्रत्यग्भूतं ब्रह्म परं संरमन्ते यस्तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि नानेत्येवं यन्मुनुमध्यस्थितवर्णान् भक्ताः काले वर्णगृहीत्यै प्रजपन्तः मोदन्ते सम्प्राप्तसमस्तश्रुतितन्त्रास्तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि मूर्तिश्चाय निर्जितं मन्दाकिनिकुन्द्रपाले याम्भोराशिसुधाभूतिसुरेभायस्या भाभ्रा हासविदौ दक्षशिरोधिस्थं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि तप्तस्वर्णछायजटाद्यूट कटाः प्रोद्बद्वीची वल्ली विराजत्सुरसिन्धुं नित्यं सूक्ष्मं नित्यनिरस्ताखिलदोषं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि येन ज्ञातेनैव समस्तं विदितं स्याद्यस्मादन्यद्वस्तु जगत्यां शशशृङ्गम् यं प्राप्तानां नास्ति परं प्राप्यमनादिं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि मत्तो मारो यस्य ललाटाक्षि भवाग्निस्फूर्गतील प्रोषितभस्मीकृतदेहः तद्भस्मासीत्यस्य सुजातः पटवासस्तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि ह्याम्भोराशौ संस्कृतिरूपे लुठतां तत्परां गन्तुं यत्पदभक्तिर्दृढनौका सर्वाराज्यं सर्वगमानन्दपयोनिधिं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि मेधावीशादिन्दुवतंसं धृतवीणौ कर्पूराभां पुस्तकहस्तं कमलाक्षं चित्ते ध्यायन्यस्य वपुर्ध्रां निमिषार्धं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि धाम्नां धाम प्रौढरुचीनां परमं यात्सूर्यादीनां यशस्य हेतुर्जगदादेः एतावान्यो यस्य न सर्वेश्वरमीड्यं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि
प्रत्याहार प्राण निरोधादि समर्थैर्भक्त्यैर्धान्तैः संयुतचित्तैर्यतमानैः स्वात्मत्वेन ज्ञायत एव त्वरया यस्तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। न्यांसीभूतान् प्राणिनयेत्पनलदाता चित्तान्तस्थः प्रेरयति स्वे सकलेऽपि कृच्येदेवः प्राक्तनकर्मानुसरः संस्थं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। प्रज्ञामात्रं प्रापितसंभिन्नजभक्तं प्राणेच्छादे प्रेरयितारां प्रणवार्थम् प्राहुप्राज्ञाविदितानुश्रवतत्त्वास्तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। यस्यां ज्ञानदेव नृणां संस्कृतिबोधो यस्य ज्ञानदेव विमोक्षो भवतीति स्पष्टं ब्रूते वेदशिरो देशिकमाज्ञो तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। चन्ने विद्यारूपपटेनैव च विश्वं यत्राद्यस्तं जीवपदे सत्त्वमपीदं भानोर्भानुष्वम्भुवदास्ताखिलवेदं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। स्वापस्वप्नजाग्रदवस्थापि न यत्र प्राणस्वेत सर्वगतो यः सकलात्मा कूटस्थो यः केवलसच्चित्सुखरूपस्थं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। हाहेत्यवं विस्मयमीयुर्मुन्मुख्या ज्ञाते यस्मिन् स्वात्मतया नात्मविमोहः प्रत्यग्भूते ब्रह्मणि यातः कदमिद्धं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। हाहेत्यवं विस्मयमीयुर्मुनिमुख्या ज्ञाते यस्मिन् स्वात्मतया नात्मविमोहः प्रत्यग्भूते ब्रह्मणि यातः कदमिद्धं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। यैषारम्यैर्मतमयूराभिधिवृत्तैराधौ क्लृप्तायन्मुनिवन्यैर्मुनिभङ्गी तामेवैतां दक्षिणवक्त्रः कृपया सावूरीकुर्याद्देशिकसाम्राट् परमात्मा। यैषारम्यैर्मतमयूराभिधिवृत्तैरादौ क्लृप्ता यन्मनुवन्यैर्मुनिभङ्गी तामेवैतां दक्षिणवक्त्रः कृपया सावूरीकुर्याद्देशिकसाम्राट् परमात्मा परमात्मा। इति श्री दक्षिणामूर्ति वर्णमाला स्तोत्रं सम्पूर्णम्। इति श्री दक्षिणामूर्ति वर्णमाला स्तोत्रं सम्पूर्णम्।